ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। या तैषः शिवतमा शिवं बभूवते धनुः। शिवाशरव्या या तव तयानो रुद्रमृडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवासन्तमया गिरिशन्ताभिशाकशीः। यामिषुं गिरिशन्तहस्ते विवर्ष्यस्तवे। शिवाङ्गिरित्रतां कुरु माहिगुंसे पुरुषं जगतो। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यदा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतो। अध्यवोचदधिवक्ता प्रथमो दैव्यो विशको। अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुणवत बभ्रुस्सु मङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेडयीमहे। असव्यो वसत्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्चदन्वनस्त्वभयोरात्रियोर्ध्यां। याश्च ते हस्तैषवः पराता भगवो वपाम्। अवतत्यदनुस्त्वगुं सहस्राक्षशिते शुधे। निशीर्यशिल्यानां मुखा शिवो नः सुमना भव। विज्यं धनुःकपद्धिनो विशल्यो बाणवागुम् उताम्। अनेशन्नस्येषव आभुरस्य निसङ्गतिः। याते हेतिर्मीडष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाया नातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो यशिस्तवारे अस्मन्निधेहितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो। नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो। नमः सस्मिञ्जराय त्विषीमते पथीनां पतये नमो। नमो बब्लुसाय विव्याधिनेन्नानां पतये नमो। नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो। नमो भवस्य हेत्यै जगतां पतये नमो। नमो रुद्राय तथाविने क्षेत्राणां पतये नमो। नमः सूताय हन्त्याय वनानां पतये नमो। नमो रोहितायस्तपतये वृक्षाणां पतये नमो। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो। नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो। नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो। नमः कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो। नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो। नमो निषङ्गिन श्रुतिमते तस्कराणां पतये नमो। नमो वञ्चते परिवञ्चते स्तायूणां पतये नमो। नमो निचेरवे परिचरायारण्यानां पतये नमो। नमः श्रुकाविभ्यो जिगागुं सद्यो मुष्णतां पतये नमो। नमोऽस्ति मध्यो नक्तञ्चरभ्यप्रकुन्तानां पतये नमो। नम उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो। नम इषुमध्यो धन्वाविभ्यश्च वो नमो। नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो। नम आयश्चद्यो श्रियद्भ्यश्च वो नमो। नमोऽस्यद्यो विद्यद्भ्यश्च वो नमो। नम आसीनेभ्यस्यानेभ्यश्च वो नमो। नमः स्वपद्यो जग्रद्भ्यश्च वो नमो। नमस्तिष्ठद्यो दावद्भ्यश्च वो नमो। नमः सभाभ्यः सभापतिभ्यश्च वो नमो। नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो। नम गुणाभ्यस्तृकुम्भतेभ्यश्च वो नमो। नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो। नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो। नमो गणेभ्यो गणपतिभ्यश्च वो नमो। नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो। नमो महद्भ्य अक्षुल्लकेभ्यश्च वो नमो। नमो रतेभ्यो रतेभ्यश्च वो नमो। नमो रतेभ्यो रथपतिभ्यश्च वो नमो।
नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारिभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीडुष्ठमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्वने च नमो अग्र्याय च प्रथमाय च नम आसवे साजिराय च नमः सेघ्र्याय च सेभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्बाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आसुसेनाय च सुरथाय च नमः सूराय च वबिन्दते च नमो वर्मिने च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृचाय च नमो दूताय च प्रहिताय च नमो निषङ्घिने शेषुधिमते च नमस्तेक्ष्णे सवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैसन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईद्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः सेङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेऽध्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः षष्ठ्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमो पगुरमाणाय च विघ्नते च नम आखिरते च प्रखिरते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नेललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममतो या ते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तयानो मृडजीवसे युमागुं रुद्राय तवसे कपद्दिने क्षयद्वीराय प्रवरामहे मतिं यदा नस्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्कृतिक्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराय जे पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते घोघ्नवतपूरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नु अधिसदेव ब्रूह्यदा च नः शर्म यच्चद्विवरः
स्तुहिश्रुतं गर्तसदैयुवानं मृगन्न भीममपहन्तुमुग्रं मृडाचरित्रे रुद्धस्तवानो अन्यन्ते अस्मन्निपपन्तु सेनाः परिणो रुद्धस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरगायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकायतनयाय मृडया मीडुष्टमशिवतमसि वोनः सुमना भव परमे वृक्ष आयुधन्निदाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकृतविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृतिं सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधिं नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवासितिकण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेशस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकासक्कबद्धिनः ये अन्नेषु विवेद्यन्ति पात्रेषु पिबतो जनानो ये पधां पतिरक्षय ऐलवृधा यव्युदः ये तीर्धानि प्रचरन्तु श्रुकावन्तो निषङ्गिनः ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याय्ये अन्तरिक्षे ये दिव्येषामन्नं वातो वरुषमिश्रवस्तेभ्यो दश प्राशेर्दश दक्षिणा दश प्रतीशेर्दशोदीशे दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं दिस्मो यश्च नो द्वेष्टि तं वो जम्भे ददामि त्रयम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषस्सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रन्नमोभिर्देवमसुरन्तु वस्याम् अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वे एष जोयगुं शिवाभिमर्शिनः एते सहस्रमयितं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वैजामहे मृत्यवे स्वाहा प्राणानां घ्रन्दिरसि रुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ॐ शान्तिः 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 ॐ अग्ना विष्णो सजोष सेमा वर्धन्तु वाङ्गिरः दुम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रशतिश्च मे दीतिश्च मे कृतश्च मे सुरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पाणश्च मे व्यानश्च मे शुश्च मे चित्तञ्च म आदीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्तञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंस च मे शरीराणि च मे ज्यैष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे वामश्च मे मश्च मे वश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राव्या च मे वृद्धञ्च मे वृद्ध्यश्च मे सत्यञ्च मे श्रद्धा च मे जगश्च मे धनञ्च मे वशश्च मे तिथश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमानं च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भूषश्च मे सुगञ्च मे सुपदञ्च म रुद्धञ्च म रुद्धिश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे चञ्च मे मयश्च मे प्रियञ्च मे अनुकामश्च मे कामश्च मे सुमनसश्च मे वद्दञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे दत्ता च मे क्षेमश्च मे दुतश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे शीरञ्च मे लयश्च मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातश्च मे दीर्घायुत्वञ्च मे निमित्तञ्च मे भयं च मे सुखं च मे शयनं च मे शूषा च मे सुदिनं च मे ऊर्क्ष मे सुनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे सग्दिश्च मे सपीतिश्च मे कृशिश्च मे वृष्टिश्च मे जैत्रञ्च मे उदुद्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे भौच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कुतश्च मे कूयवाश्च मे नञ्च मे क्षुच मे व्रेहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे
अस्मा च मे मृत्तिका च मे गर्यश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीसञ्च मे तपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मे आपश्च मे वीरुदश्च मे औषधयश्च मे कृष्णपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञकल्पन्ता वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुष मे वसतिश्च मे कर्मच मे शक्तिश्च मे अर्धश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्दश्च मे सोमश्च मे इन्दश्च मे सविता च मे इन्दश्च मे सरस्वती च मे इन्दश्च मे पूषा च मे इन्दश्च मे बृहस्पतिश्च मे इन्दश्च मे मित्तश्च मे इन्दश्च मे वरुणश्च मे इन्दश्च मे त्वष्टा च मे इन्दश्च मे धाता च मे इन्दश्च मे विष्णुश्च मे इन्दश्च मे शनौ च मे इन्दश्च मे मरुतश्च मे इन्दश्च मे विश्वे च मे देवा इन्दश्च मे पृथिवी च मे इन्दश्च मे अन्तरिक्षं च मे इन्दश्च मे द्यौश्च मे इन्दश्च मे दिशश्च मे इन्दश्च मे मूर्धा च मे इन्दश्च मे प्रजापतिश्च मे इन्दश्च मे अगुंसश्च मे रश्मिश्च मेधा आभ्यश्च मेधिपतिश्च अपागुंसश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च आश्नश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च आग्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च ऋतुग्रहाश्च मे तिग्राह्याश्च मे इन्द्राग्रश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सतमे सावित्रश्च मे सतमे सारसतश्च मे पौष्णश्च मे पात्निपतश्च मे हार्योजनश्च मे यज्ञश्च मे बर्हिश्च मे वेदिश्च मे दिष्ण्याश्च मे सुषश्च मे सवसाश्च मे ग्रावाणश्च मे स्वरचुप्रवाश्च मे दिशवने च मे द्रोणकृतश्च मे वायुव्याञ्च मे पोतवृश्च म आधवनीयश्च म आग्नेयेन्द्रञ्च मे हविरुद्दानञ्च मे गृहाश्च मे सतश्च मे पुरोडाशाश्च मे पशताश्च मे भृतश्च मे सुखाकारश्च मे अग्निश्च मे गर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे ऋतिश्च मे द्यौश्च मे शक्वरीरङ्गुलयोदिश्च मे यज्ञेन कल्पन्तामृश्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च व्रतञ्च मे होरात्रयोः दृष्ट्या बृहद्दतन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वस्सा च मे त्रयविश्च मे त्रयवी च मे दित्यवार्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवार्च मे तुर्यविही च मे पष्टवार्च मे पष्टौही च मुक्षा च मे वशासमसवश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञपतां प्राणो यज्ञपतामपानो यज्ञपतां यानो यज्ञपतां चक्षुर्यज्ञपतागश्रोत्रै यज्ञपतां मनो यज्ञक्लपता वाग् यज्ञक्लपतामात्मा यज्ञक्लपता यज्ञो यज्ञेन कल्पताम् एका च मे तस्सच्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे शतश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विगुंचतिश्च मे चतुर्विगुंचतिश्च मे अष्टाविगुंचतिश्च मे द्वात्रिगुंचच्च मे षट्त्रिगुंचच्च मे चत्वारिगुंचच्च मे चतुश्चत्वारिगुंचच्च मे अष्टाचत्वारिगुंचच्च मे वाजश्च प्रसवश्चापिजश्च कृतश्च शुभश्च मोर्धा च व्यस्नियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च ॐ यदा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्ता मदानि सुगुंससद्विश्वे देवासु उक्तवाच पृथिवीमातर्मा माहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्या मनुष्येयव्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः शान्तिः शान्तिः।